श्री शनि वज्र पंजर कवचम ओम अस्य श्री शनेश्चर वज्र पंजर कवचस्य कश्यप ऋषि अनुष्टुप छंदः श्री शनेश्चर देवता श्री शनेश्चर प्रीत्यर्थे जपे विनियोगः ध्यानम नीलांबरो नीलवपुः किरीटी रुद्रस्थितस्त्रासकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः ब्रह्म उवाच शृणुध्वं ऋषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरीदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनेश्चरप्रीतिकरं सर्वसौभाग्यदायकम् कवचम् ओम श्री शनेश्चरः पातु बालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्दौ पातु शनेश्चव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पात्वा स्थितस्तथा नाभिं ग्रहपति पातु मंदः पातु कटिं तथा उरु ममांतकः पातु यमोजानुयुगं तथा पादौ मंदगतिः पातु सर्वांगं पातु पिप्पलः अंगों पांगानि सर्वाणि रक्षन् मे सूर्यनन्दनः फलश्रुति इत्येतत् कवचं दिव्यं पटेत् सूर्यसुस्तस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्यय जन्म द्वितीयस्तो मृत्युस्थानगतोऽपि वा कलत्रस्तो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्ते सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितपुरा द्वादशाष्टमजन्मस्तदोषान्नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः इति श्रीब्रह्माण्डपुराणे ब्रह्मनारदसंवादे शनिवज्रपञ्जरकवचम्।